वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं कुर्यात्। श्री गुरुभ्यो नमः। सर्वेषामपि संस्कृत बांधवानां अस्मिन् कार्यक्रमे हार्दं स्वागतम्। वयं सर्वे अपि जानीमः एव यत् चतुर्दश दिनात्मकं यत् संस्कृत संभाषण शिबिरं वयं कृतवन्तः तस्य कार्यक्रमस्य अद्य समारोपः जायमानः वर्तते। एतादृशे अस्मिन् कार्यक्रमे भवन्तः सर्वे अपि भागं गृहीतवन्तः इति अत्यन्तं सन्तोषस्य विषयः। एवञ्च एतादृश कार्यक्रमस्य निर्विघ्नतया समाप्त्यर्थम् आदौ मङ्गलाचरणं कर्तुम् अहं नीलं माताजी वदामि। अनन्तरम् एतस्य कार्यक्रमस्य स्वरूपम् इत्यादिमपि वयम् अत्र पश्यामः। आदौ नीलं माताजी मङ्गलाचरणं करोति। हरे कृष्णाचार्य, धन्यवाद। गोविंद दामोदर माधवीति स्तोत्रम्। करारविंदे न पदारविंदम् मुखारविंदे विनवेशयन्तम् बटस्य पत्रस्य पुटेशयानम् बालं मुकुन्दं मनसा स्मरामि। श्री कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेवा। जिह्वे पिब स्वामृत में तदावे गोविंद दामो दर माधवेति। गोविंद दामो दर माधवे विक्रेतु कामाखिल गोप कन्या मुरारी पादार्पित चेत वृत्ति। दत्थादिकं मोहवशाद वोचद गोविंद दामोदर माधवेति। गोविंद दामोदर माधवेति। ग्रहे ग्रहे गोपवधू कदंबा सर्वे मिलत्वा समवाप्य योगम्। पुण्यानि नामानि पठन्त नित्यं गोविंद दामोदर माधवेति। गोविंद दामोदर माधवेति। सुखं शयानं निलये निजेपि नामानि विष्णु प्रवदन्त मत्या। तेनेक्षितं तन्मयतां व्रजन्ति गोविंद दामोदर माधवेति। गोविंद दामोदर माधवेति। जिह्वे सदैवं भज सुन्दराणि नामानि कृष्णस्य मनोहराणि। समस्त भक्तार्थ विनाशनानि गोविंद दामोदर माधवेति। गोविंद दामोदर माधवेति। सुखावसानीदमेव सारं सुखावसानेनेव ज्ञेयं। देहावसानीदमेव जाप्यं गोविंद गोविंद दामोदर माधवेति। गोविंद दामोदर माधवेति। गोकुंद दामोदर माधवेति। श्री गोविंद दामोदर स्तोत्रम् की जय। हरे कृष्ण। अत्यंतम सुंदरम गीतम गीतवत्यै मंगलाचरणं च कृतवत्यै मात्रे
नीलमायै धन्यवादाः साधुवादाः च एवमेव अस्य कार्यक्रमस्य अत्र यद्यपि मुख्यातिथि महोदयः कुत्रचित् कार्यान्तरे नाम आगन्तुम् अशक्तः अधुना प्रायः विलम्बेन आगमिष्यति तथापि तेषां वयम् अत्र हार्दं स्वागतं व्याहरामः अत्र तावत् एतस्य वर्गस्य यः आरम्भः अस्ति सः अति रुचिकरः अस्ति नाम शिक्षकाः अवश्यं संस्कृतं पठन्ति अध्यापकाः अनन्तरं छात्राः अपि अवश्यं संस्कृतं पठन्ति परन्तु भरतमहोदयस्य चिन्तनम् इत्युक्ते द्वितीयमेव अस्ति भिन्नमेव अस्ति वयं न केवलं छात्राणां कृते संस्कृतं पाठयामः अपि तु न केवलं शिक्षकाणां कृते संस्कृतं पाठयामः अपि तु यत्र ते बालकाः यत्र तेषां मूलम् अस्ति तत्रैव यदि वयं संस्कृतं प्रापयामः तर्हि अवश्यं बालानां विकासः भवितुम् अर्हति इति महोदयस्य अत्यन्तं नाम चिन्तनं बहु गभीरम् अस्ति नाम एषः पर्णानाम् उपरि जलसेचनापेक्षया मूले जलं स्थापयति यस्य च लाभः अवश्यं भवति एव एतादृशस्य महोदयस्य अत्र हार्दं वयं धन्यवादं सर्वे अपि कर्तुम् इच्छामः यतोहि सर्वेषामपि अस्माकं कारणेन एतस्य कारणेन एव एषः कार्यक्रमः अत्र समागतः समारब्धः अधुना च एतस्य कार्यक्रमस्य समारोपः अत्र जायमानः अस्ति केसिशिक्षायाः विषये वक्तव्यं चेत् केसिशिक्षा तु भारतीयसंस्कृतेः भारतीयसंस्कृतिं च वर्धयितुं संस्कृतभाषां च सर्वत्र विश्वे व्यापयितुं एव आरब्धा अस्ति भगवतः श्रीकृष्णस्य कृपया केसिशिक्षायाः वर्धनं जायमानम् अस्ति इतोपि अग्रे एवमेव जायताम् इत्येव अस्माकं सर्वेषामपि नाम सहयोगः अपि तत्र आवश्यकः अस्माकं सर्वेषाम् उत्तमा बुद्धिरपि अत्र आवश्यकी अस्माकं सर्वेषां विचाराः अपि अत्र आवश्यकाः तदा एव केसिशिक्षा अग्रे गन्तुं शक्नोति धर्मार्थकाममोक्षादीनां सर्वेषामपि विचारम् अत्र कृत्वा एतस्य केसिशिक्षा समूहस्य महोदयेन स्थापना कृता अस्ति इत्यस्य तु नाम फलम् इदानीमेव अस्माकं कृते लब्धम् अग्रेपि एवमेव फलानि बहूनि अस्माकं कृते प्राप्नुवन्तु इत्येव अस्माकम् आशा अस्ति औपचारिकरूपेण पुनः अधुना भरतमहोदयम् एव केसिशिक्षायाः परिचयार्थं यद्यपि सर्वेषां परिचयः अस्ति एव तथापि अग्रे अतिथिमहोदयः यः आगमिष्यति तेषां च किञ्चित् परिचयं लघु सर्वेषां स्वागतभाषणं च कर्तुं भरतमहोदयम् अहम् अत्र आह्वयामि महोदय कृपया अत्र आगत्य सर्वेषां स्वागतं परिचयं च क्रियताम् इति धन्यवादः महोदय सर्वेभ्यः नमो नमः एतत्तु महाभाग्यमेव वैष्णवानां सङ्गं प्राप्तुं एतत् सर्वं प्रचरति कृष्णकृपया एव एक मेलने तीर्थपादमहोदय वा अहं किञ्चित् विस्मृतवान् प्रायः इतोपि द्वौ वा ते उक्तवन्तः यथा पितरौ कृते यदि संस्कृतसम्भाषणशिबिरं यदि करोति चेत् इतोपि उत्तमं भविष्यति अस्माकं कृते अपि एतत् बहु आवश्यकं यदि वयं सम्यक् जानन्ति चेत् जानन्ति तर्हि अस्माकं बालकानां कृते अपि वयं सम्यक् संस्कृतं पाठयितुं शक्नुमः पाठयितुं पुनः वयमपि सम्भाषणं गृहे एव संस्कृतवातावरणनिर्माणं कर्तुं शक्नुमः इति अपि एकः विचारः आगतः मेलने ते भवन्तः सर्वे जानन्ति तदनन्तरं तत्पूर्वमेव आसीत् यथा विचारः परन्तु समय सर्वं काल भगवतकृपा एव सर्वं
संयोजयति तथा किञ्चित् विलम्बेन जातः परन्तु इदानीं चतुर्दश दिनांकः संपूर्ण अभवत् इति बहु उत्तम विचारः बहु उत्तम समाचारः चतुर्दिन तु प्रति अस्माकं जीवने तु आयाति पुनः जायते परन्तु एतावत् शैक्षणिक रूपेण संस्कृत तत्तु संस्कृत रूपेण यदि अस्माकं कृते एतद् एक अवकाशः प्राप्यते इति एतद् रोहित महोदयेन एतत्तु संभविष्यति संभवते अभवत् इदानीं पूर्व अग्रे अपि तस्य कृपाकटाक्षम् अस्माकम् उपरि आवश्यकम् नाम गुरु यदि एतत्तु बहु वैज्ञानिकरूपेण अपि बहु विचित्रम् अस्ति अस्माकं मध्ये तुलसीवल्लभप्रभु आगतः अहं स्वागतं व्याहरामि प्रभुजी स्वागतं प्रभु हरे कृष्ण हरे कृष्ण नमो नमः हरे कृष्ण धन्यवादः अहं परिचयं ददामि एतद् वाक्यम् उक्त्वा यदि शिक्षकाः यदा शिक्षकाः तस्य किञ्चित् वक्तुमिच्छति वा पाठयितुमिच्छति तदा कथं तस्य विचारः कथम् अस्माकं मनसि आगच्छति इति एकः वैज्ञानिकरूपेण एकः बहु विस्मयविषयम् अस्ति नाम तत् शब्दरूपेण तस्य मुखेन आगच्छति पुनः वयमपि शब्दरूपेण स्वीकुर्वन्ति परन्तु तस्य विचारः कथम् अस्माकं मनसि एकः बीजरूपेण कथम् आगच्छति इति वैज्ञानिकप्रश्नम् अस्ति तत्तु तस्मात् वदति श्रद्धा आवश्यकं पुनः कृपाकटाक्षमपि आवश्यकं तदा एव सर्वं विचारमपि अस्माकं मनसि सम्यक् एक तस्य पुष्पमपि आगच्छति तस्य फलमपि प्राप्तुं शक्नुमः इदानीम् अस्माकं मध्ये तुलसीवल्लभप्रभु तस्य पूर्वाश्रम नाम तुषारबन्धोपाध्यायमहोदय अस्माकं मध्ये उपस्थितः बहु आनन्दविषयः एतत्तु अस्माकं महोभाग्यः इति अहं मन्ये सर्वे जानन्ति तुषारबन्धोपाध्यायं किञ्चित् तस्य विषये अहं किञ्चित् परिचयं दातुम् इच्छामि महोदय तु संस्कृतविचारेण बहु दीर्घं पठितवान् पूर्वं हरिनामामृतव्याकरणं पुनः संस्कृतभारत्याः संस्कृतभारतेः यद् सम्भाषणकार्यक्रममपि बहु संवत्सराणि प्रायः चत्वारि संवत्सराणि वा पञ्चसंवत्सराणि इति सम्यक् तत्र कार्यमपि कृतवान् संस्कृतभारती नाम्ना सर्वे जानन्ति संस्था तदनन्तरं वृन्दावने अपि सः हरिनामामृतव्याकरणं बहु सम्यक् पठितवान् इदानीं सः शिक्षकरूपेण पाठयति अपि संस्कृतवर्धनार्थं सः मायापुर् इन्स्टिट्यूट् भवन्तः प्रायः सर्वे जानन्ति तत्रापि सः पाठयति वृन्दावनीनगरे इदानीं सः वसति तत्रापि संस्कृतवर्धनार्थं भक्तिवर्धनार्थं भक्तिप्रचारम् एतत् सर्वं बहु सम्यक् रूपेण सः कार्यं करोति महोदय पुनः अस्माकं मेलनमपि मायापुरनगरे अपि पूर्वं कृष्णकृपया प्रजायते तत्र एव अहं बहु
तस्य संस्कृत विषयेन वा भक्ति विषयेन वा तस्य विचारं श्रुत्वा अहमपि बहु मम हृदये बहु एक बांधव्यम् इति प्रजायते पूर्वं तत् कृष्णकृपा एव वैष्णव संगम अपि मया प्राप्तः पूर्वं प्रभु वर्येण तदनन्तरं केसी शिक्षायाम् अपि तस्य अतिथि रूपेण एव इदानीं द्वितीयवारं वा तृतीयवारं एतत् कदा शिक्षक रूपेण इति आगच्छति इति अहमपि बहु चिन्तयन् अस्मि। भागवत विषये तु प्रभु वर्यः तु बहु दीर्घरूपेण बहु व्याख्यानं तु बहु उत्तमम् आसीत् पूर्वम् अस्माकं संस्कृतशिबिरमपि जायते पूर्वं संस्कृतसप्ताहम् इति कार्यक्रमं तु पुनः पुनः श्रवणीयं श्रवणं कर्तव्यं। यूट्यूब् मध्ये तस्य लेक्चर्स् अपि अस्ति अप्लोड् कृतवन्तः वयं केसी शिक्षा यूट्यूब् चानल् मध्ये पश्यामः प्रभुवर्येण पुनः भागवतश्रवणं संस्कृत भाषया एव इच्छा अस्ति तथा पश्यामः कृष्णकृपया कथं सम्भविष्यति। एतत् सर्वम् अहं किञ्चित् उक्त्वा प्रभुवर्येण अहं स्वागतं व्याहरामि। किञ्चित् अस्माकं कृते किञ्चित् वदतु इति धन्यवादः। हरे कृष्ण नमः सर्वेभ्यः। देशे शिक्षा संस्था द्वारा प्रणयनः चतुर्दशदिवसात्मकं संस्कृतसम्भाषण वर्ग इति प्रचालितं वा रोहित शर्मा महोदयेन एव कृतमिति मन्ये। अतः भवतां सर्वेषां प्रति मम दण्डवन्नतिं प्रणिपत्य मनसा वचसा च अहमपि किञ्चित् वक्तुं प्रयते। भरतचंद्र महोदयेन अत्यंत हृद्यतया माम् आहूतम् इति विचिन्त्य अहमपि नितरां आनन्दितोऽस्मि। इदानीं सम्यग्रीत्या ते ब्रुवन्ति खलु तद्दृष्ट्वा मुदामहे संस्कृतेनैव निर्गलितरीत्या ब्रवीति। भवतु भवद्भिः ये ये प्रयत्नाः क्रियन्ते संस्कृतस्य संवर्धनाय संरक्षणाय तत्र ममापि अत्यन्तं यद् इदं सर्वं दृष्ट्वा अहमपि नितरां हृष्टोऽस्मि यत् वर्षत्रयं वा भवति एषा केशी शिक्षा संस्थानः वर्षत्रये पदं दधति वा? प्रथमवर्षे एव आचार्य। तथापि भवतां संस्कृते अत्यन्त रुचिरस्ति इति दृष्ट्वा नितरां मोदामः। भवतु यदा तदा यथा तथा तथैव कृष्णसत्कथा मया दीयतां तथा कृपा विधीयताम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्य अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादिन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। असंख्य कल्याण गुणगण निलयः भगवतः भागवतस्य अनुकंपया अहमपि किञ्चित् वक्तुं प्रयते। संस्कृतं नाम दैवी वा अन्वाख्याता महर्षिभिः इति रीत्या एषा भाषा देववाणी इति उच्यते। देवाः अनया भाषया भाषन्ति, न केवलं भाषन्ते, ते
सर्वेपि देवाः भगवतोपि संस्कृतेनैव तेषां सर्वमपि आदेश निर्देशादिकं संस्कृतेनैव प्रदत्तवन्तः। अस्माकं वेदाः पुराणानि ऋषयः सर्वमपि अस्माकं वाङ्मयं संस्कृतेनैव उपनिबद्धाः वर्तन्ते। संस्कृतं विहाय शास्त्राणां परिकल्पनामपि वयं कर्तुं न पारयामः। कियन्तो शब्दास्तत्र कियन्तो विषयास्तत्र तत्तु केवलं संस्कृतेनैव वयं प्रतिपादयितुं शक्नुमः। तस् अनुवादेभ्यः यथावत् तत्त्वस्य अवबोधनं नैव भवितुम् अर्हति। यथा मया प्रागेव उक्तं यत् कालिदासस्य अभिज्ञानशाकुन्तले एकः प्रसङ्गः आयाति। सर्वदमनः शकुन्तलायाः पुत्रं सर्वदमनः बाल्यकाले अत्यन्तदुष्टः आसन्। ते सर्वदैव यत्कोऽपि प्राणिनः तत्र आगच्छन्ति पशवः तान् उत्पीडयन्ति। कदाचित् एकः सिंहशावकः सः अघृणन् एवं गृहीत्वा सः क्रोडे तं शावकं स्वीकृत्य सः वदति जृम्भस्व जृम्भस्व दन्तांस्ते गणयिष्यामि इति दृष्ट्वा आश्रमस्थाः वदन्ति भो अयं बालकस्तु नितरां दुष्टोऽस्ति अत्रत्यानि सर्वान्वपि सत्त्वानि सः पीडयति इति कृत्वा कोऽपि आश्रमस्था एकः एकं मृण्मयं मयूरम् आनीय तस्मै ददु। तदनन्तरं कोऽपि वदति भरतः भरतः शकुन्तलावण्यं पश्य। शकुन्तः इति पक्षिणः न मयूरः शाकुन्तलावण्यं पश्य इति शाकुन्तलावण्यं पश्य। शाकुन्तला इति वर्णचतुष्टयं श्रवणानुपदं सः सर्वदमनः भरतः वदति मम माता कुत्र। शकुन्तला इति अक्षरचतुष्टयं श्रवणेनैव तस्य मातुः स्मरणम् आयाति मम माता कुत्र इति ब्रवीति। कस्माभिः इदम् अस्माभिः भाषान्तरैः अनुवदितुं शक्यते वा? यदि अनुवद्यते चेत् तस्य मातुः स्मरणं कथम् आयाति? न आयाति एव। अतः तादृशाः विषयाः सन्ति शास्त्रेषु यद् अनुवादेषु वयम् आनेतुं नैव शक्नुमः। अत्र तु बहवो जनाः ब्रवीति यद् ब्रुवन्ति यद् वयं तु अनुवादमाध्यमेनैव शास्त्राणाम् अध्ययनं कुर्मः तेनैव शास्त्राणां शास्त्रस्य सिद्धान्तस्य तत्त्वस्य अवगमनं भवति। हरे कृष्ण महोदय, प्राय विद्युत गतः तत्र द्रष्टुं शक्यते वा? द्रष्टुं न शक्यते, ध्वनि श्रूयते गुरु आचार्य। अलम् किमपि जातं भवतु नाम। तर्हि तत् श्रवणेनैव तस्य मातुः शाकुन्तला इति अक्षरचतुष्टयं श्रवणेनैव भरतस्य मातुः स्मरणम् आगतम्। तत्तु कस्मिन्नपि भाषायाम् अनुवद्यते चेत् तत्र मातुः स्मरणं कथम् आयाति? न आयाति एव। तथैव
बहवो विषया सन्ति अस्माकं शास्त्रेषु यद् अनुवादेषु आनेतुं नैव शक्यते। यथा मया पुरा उक्तं शास्त्रज्ञ मर्मज्ञ प्रारब्ध कर्म इति कर्म इति शब्दस्य अनुवाद अनुवाद अनुवादः न भवितुम् अर्हति। यद् वयं हिंदी भाषा मराठी भाषायाम् अपि यद् वदामः कर्म कर्म तत्तु मुख्यरूपेण संस्कृत शब्दः एव। कर्मस्य यद्यपि आंग्लभाषायाम् अनुवाद भवति फ्रूटिव रिजल्ट्स इति उच्यते, परंतु प्रारब्धस्य कीदृशं भविष्यति? प्रारब्धस्य यद्यपि भवति चेत् अप्रारब्धस्य कथं भवति, क्रियमाण प्रारब्धस्य कथं भवति? अनेनैव रीत्या बहवो विषयाः सन्ति, बहवः विषयाः सन्ति यद् अनुवादेषु वयम् आनेतुं नैव शक्नुमः। अतः यदि कोऽपि भारतीया संस्कृतिः अधिजिगमिष्यति, यदि कोऽपि भारतीया संस्कृतिः सम्यक् अधिगन्तुम् इच्छन्ति तेन संस्कृतम् अवश्यमेव अभ्यसनीयम्। संस्कृतं विहाय तन्न भवितुम् अर्हति। एका लघ्वी पुस्तिका आयाति अस्माकं संप्रदाये एकादशी महात्म्यम् इति, तत्र लिखितं वर्तते यत् उल्लंघनमेव उपवासः इति इत्यादि इत्यादि, उल्लंघनमेव उपवासः। तत्र एकः लघु कणिका आयाति, तत्र लिखितमस्ति विशेषेण द्रष्टव्य विशेषद्रष्टव्य नोट् इति आयाति। तत्र लिखितं यद् न भोक्तव्यं न भोक्तव्यं न भोक्तव्यं हरेर्दिने, एकादश्यां तिथौ न भोक्तव्यं, परन्तु ये बालाः सन्ति अष्टवर्षात् न्यूनाः एवं च अशीतिवर्षात् ऊर्ध्वः वृद्धाः बालाः एवं च रुग्णजनानां कृते एकादशी पालनस्य विधिर्नास्ति, तत्र शैथिल्यं विद्यते। तत्तु संस्कृतेन असमर्थपक्ष इति उच्यते, इनकेपेबल्स, असमर्थपक्षे विधिर्नास्ति, उपवासस्य विधिर्नास्ति इति। तथैव वयमपि आचराम, ये भारतीयाः संस्कृतं पठितुं शक्नोति तेपि वदति भो अयं तु अतीव क्लिष्टं, बहवः नियमानि अत्र भवन्ति, बहूनि नियमानि विद्यन्ते, तद् वयं व्याकरणनिबद्धया भाषया वयं व्यवहर्तुं नेस्महे इति कृत्वा ते संस्कृतं न पठति। अतः व्याकरणनिबद्धया भाषया वयं व्यवहर्तुं नेष्महे इति उक्त्वा ते संस्कृतात् दूरे भवति, अतः वयं दूरे भवामः, वयं पठितुं न शक्नुमः। तदपि न साधु, कयाव भाषया व्याकरणनियमाः न सन्ति, किं संस्कृतस्य एकस्यैव वा? मराठी भाषायां व्याकरणनियमः नास्ति, कन्नडभाषायां नास्ति, हिन्दीभाषायां नास्ति, आङ्ग्लभाषायां नास्ति। अतः यदि भारतीया बालाः भिन्न भिन्न भाषासु वैदेशिक भाषासु यथा इंग्लिश रशियन जर्मन फ्रेंच इति पठति न वा? भारतवर्षे मया दृष्टं गूगल मध्ये यत् भारतवर्षे 37,000 बृहत् बृहत् भाषा प्रशिक्षण केन्द्राणि विद्यन्ते, ऑर्गनाइजेशंस बृहत् बृहदा बृहदाकारेण, लघु लघु तु सर्वत्र स्पोकन इंग्लिश इति विद्यते एव, तत्र सर्वे गत्वा आङ्ग्लभाषां पठन्ति एवं च तस्मिन्नेव भाषां निर्गलितरीत्या ब्रुवन्ति च। यदि यत् भाषा अस्माकं नास्ति तस्मिन् भाषायां वयं
निष्णाताः भवितुं शक्नुमः तर्हि कथं संस्कृतेन भवितुं न शक्नुमः। अतः एकमेव कारणं तत्र वयं वक्तुं पारयामः, अश्रद्धा। अश्रद्धैव भवतः प्रतिभा बध्नाति। यदि सा अश्रद्धा दूरीक्रियते चेत् सर्वे संस्कृतभाषायां वदेयुरेव। संस्कृतभाषायां शास्त्राणाम् अवगमनम् अस्माभिः भवेयुरेव, कुतो न। कृते प्रयत्ने किं न लभेत, एवं सन्ति विचारा। धीर भगीरथ वंशोऽस्माकं, वयन्तु कृतनिर्धार, वयन्तु कृतनिर्धार। यदि प्रचेष्टाम चेत् अवश्यमेव भवेयुरेव, कुतो न। यथा शास्त्रेषु उद्घोष्यते, गच्छन् पिपीलिको याति योजनानां शतै शतान्यपि, अगच्छन् वैनतीयोऽपि पदमेकं न गच्छति। पिपीलिका वा भवतु, पिपीलिका लघु लघु पदानि भवन्ति, परन्तु प्रचेष्टते चेत् ते तु गच्छति एव, परन्तु वैनतेयः गरुडः, अहं तु नितरां वेगवानोऽस्मि इति विचिन्त्य सः यदि एकत्रैव तिष्ठति तर्हि सः अग्रे गन्तुं न पारयति। तथैव पिपीलिकावत् यदि वयं प्रचेष्टामः चेत् कदाचित् तत्तु भवेयुरेव। अत्र मुख्यरूपेण यत् अश्रद्धा अस्माकं हृदि वर्तते, यद् भीतिर्वर्तते, तत्तु सम्भाषणमाध्यमेनैव अपगच्छति। अतः यद् भवद्भिः प्रचेष्टितं सम्भाषणवर्गस्य आयोजनं तत्तु अत्यन्तश्लाघनीयं। सामान्यरूपेण यदा बालकस्य जन्म भवति तदनन्तरं सः स्वतः मेव स्वमातृभाषायां वक्तुं समर्थः भवति। माता एव वदति, तच्छ्रुत्वा सः अपि ब्रवीति। तथैव यया भाष्यते सा भाषा। अतः यदि वयं तथा परिवेशस्य निर्माणं कुर्मः यत्र सर्वे संस्कृतेनैव ब्रुवन्ति, परस्परयोः वार्तालापम् अपि संस्कृतेनैव भवति, तत् श्रवणेनैव अस्माभिः संस्कारो जायते। तस्मिन्नेव संस्कारवशात् अग्रे अस्माकं व्याकरणे शास्त्रेषु प्रवेशस्तु अत्यन्त सरलतया भवति। इदानीं तु अहं मुख्यरूपेण शास्त्राणामेव अध्ययनमेवम् अध्यापनं कुर्वन् अस्मि। तदा मया दृष्टं ये छात्राः इतः पूर्वं सम्भाषणं कृतं तेषां कृते संस्कृतस्य अवगमने तथा कष्टं न भवति यथा जनाः ये केवलं व्याकरणम् अधीत्य आगच्छन्ति। व्याकरणं तु आवश्यकं, खलु? व्याकरणं विहाय न भवितुम् अर्हति। तदर्थमेव स्थगितः अभवत् आचार्य। वयं केवलं व्याकरणं पठामः, व्याकरणं व्याकरणं रामः रामो रामः इत्येव कुर्मः, तदापि संस्कृतभाषायां न वदामश्चेत् तत्तु न स्थीयते। परन्तु यदि भाषायाः प्रवेशः भवति अस्माभिः, यदि वयं किञ्चिदपि लघु लघु वाक्यानि अपि निर्मीय यदि वक्तुं पारयामश्चेत् तेन अनुप्रेरणा अपि भवति, एवं च शनैः शनैः आयाति एव। अतः भवद्भिः ये प्रयत्नाः कुर्वन्ति तद्दृष्ट्वा नितरां हृष्टोऽस्मि, आह्लादितोऽस्मि। अनेनैव वर्त्मना गच्छन्तु, गच्छन् पिपीलिकोऽयं याति योजनानां शतान्यपि इति विदित्वा अग्रे सरन्तु। बालानां बाल्यकालादेव संस्कृतसम्भाषणे पारङ्गतः समर्थाः कुर्वन्तु। एतत्तु अस्माभिर्सम्प्रदाये नितराम् आवश्यकम्। अन्यासां सम्प्रदाये तु यथा शङ्करसम्प्रदाये एवं च श्रीसम्प्रदाये, रामानुजसम्प्रदाये, माध्वसम्प्रदाये
सर्वत्र संस्कृतस्य संप्रसारणं संरक्षणं पृष्ठपोषकता तु दृश्यते एव ते कुर्वन्ति सम्यक् रीत्या कुर्वन्ति शंकर संप्रदाय प्रातः काले यद् भाषणं भवति तत् संस्कृतेनैव भवति अतः ते विद्वभायं गच्छन्ति स्वस्व सिद्धान्तस्य प्रतिष्ठापनं संस्कृतेनैव कुर्वन्ति संप्रदायभूतः शास्त्राणां अध्ययनमपि संस्कृतेनैव कुर्वन्ति परन्तु अस्माभिः संप्रदाये संस्कृतस्तु नितराम् उपेक्षितम् अतः संस्कृतस्य पुनः प्रतिष्ठापनम् अत्यावश्यकम् संस्कृतं विहाय यदि संस्कृतस्य लोपः भविष्यति चेत् सिद्धान्तस्यापि लोपः भविष्यति यतो हि तत् केवलं संस्कृतेनैव निहितमस्ति तद् बलम् अन्यथा किं प्रयोजनम् आसीत् शंकराचार्यस्य शंकराचार्य यदा चिन्तितं मया सनातनधर्मस्य संरक्षणाय वेदान्ततत्त्वस्य प्रचारं करिष्यामि इति यदा तैः चिन्तितवन्तः तत्क्षणात् तैः चिन्तितवन्तः तत्तु संस्कृतेनैव भवेत् किं प्रयोजनम् आसीत् ते तु तमिळदेश केरलदेशीयाः आसन् रामानुजाचार्य तमिळदेशीयाः आसन् माधवाचार्यः कन्नडदेशीयः आसन् ते किमर्थं स्वस्वमातृभाषायां स्वकीयं ग्रन्थं न रचितवन्तः किं तेषां स्वमातृभाषासु प्रतिर्नासीत् इति वा तथा नास्ति तैः चिन्तितवन्तः यद् यदि मया इमं ग्रन्थं संस्कृतेनैव रचयेयं तर्हि आसेतु सीतनकम् अस्मिन् ग्रन्थाय स्पृहयेयुः यदि अहम् इमं ग्रन्थं स्वमातृभाषायां रचयेयं तर्हि केवलम् एतत् प्रान्तीयाः एव जनाः पश्येयुः अन्यत् न पश्येयुः अतः तेषां वेदान्ततत्त्वप्रचारस्य अभिलाषा तैः संस्कृतेनैव ग्रन्थान् विरचयितुं प्रोदिताः यदि चिन्तयतु यदि माध्वाचार्य वर्येण संस्कृतेनैव भाष्याणाम् एवं च सिद्धान्तस्य प्रणयनं न कृतवन्तः आसन् चेत् अद्य वयं कथं तत् ज्ञातुं पारयामः तत्र कन्नडभाषायां बहु सङ्गीतानि भवन्ति वयम् उत्तरप्रदेशीया तत्तु न शृणुमः तद् अस्माकं कृते रुचिकरः न भवति पुनश्च यदि कोऽपि सङ्गीतमस्ति चिन्तयतु यदि एकं सङ्गीतं विशिष्टसङ्गीतं कोऽपि कन्नडभाषायाम् अस्ति तद् भरतचन्द्रमहोदयः प्रातःकाले उत्थाय प्रतिदिनं गायाति परन्तु तत् मह्यं न रोचते यतोहि अहं तत् अवगन्तुं न पारयामि इदानीं मया पृष्टं यद् भो भवान् प्रातः उत्थाय प्रत्येकस्मिन् दिवसे गायाति अतः मत्कृते तस्य अनुवादं कुर्वन्तु इदानीं भरतचन्द्रमहोदयेन तस्य अनुवादं कृत्वा गायाति वदतु तद्भावम् अहं प्राप्तुं शक्नोमि वा अनुवादानन्तरं तद्भावं यद् सङ्गीतं कन्नडभाषायां रचितं यद् सङ्गीतं हिन्दीभाषायां रचितं तस्य यदि अन्यासु भाषासु अनुवादः क्रियते चेत् तद्भावम् आयाति वा न आयाति तद् यद् भावं वर्तते तद्भावं न आयाति तथैव यदि अस्माकं भारतीयभाषासु अनुवादेव तद्भावं न आयाति तर्हि चिन्तयन्तु तस्य अनुवादः यदि आङ्ग्लैः क्रियते चेत् यद् मूलभूतभावः अस्ति तत् अपगच्छति एव तद् वयं तत् मिष्टता सुमिष्टता तद् यद्
निगूढः भावः विद्यते तद् वयं प्राप्तुं न शक्नुमः अनुवादे तद् न भवितुम् अर्हति एवं च संस्कृतस्तु अनुवादेषु कदापि आनयितुं न शक्नोति संस्कृत इज नॉन ट्रांसलेटेबल एवं च कियन्तो यद् शब्दावली विद्यते खलु वोकैबुलरी तत्तु एतावत् बृहत् अस्ति तत् अन्यासां कस्यामपि भाषायां न विद्यते बहवो शब्दाः विद्यन्ते असंख्यानि असंख्याताः शब्दाः विद्यन्ते तत्तु अन्यासां कस्यामपि भाषायां आंग्लभाषायां तु नास्ति एव अस्माकं भारतीयभाषासु तदेव संस्कृतानि वयं ब्रूमः परंतु आंग्लभाषायां तु न विद्यते एव तस्य यदि अनुवादः क्रियते चेत् अन्यत् किमपि भावम् आयाते परंतु तद् यद् भावम् अस्ति पश्यन्तु दशमस्कन्धे यद् गोपीगीतादिकं वर्तन्ते एवं च उद्धवगोपीसंवादादिकं तत्र ये ये भावः तत्र प्रस्तुतमस्ति यत् मान आंग्लभाषायां प्रेम एतदर्थ केवलं लव एलोवि तदेव वर्तते मान अभिमान अनुराग अभिसार विप्रलम्भ संभोगरसः एतेषां कथम् अनुवादेषु आनेतुं शक्यते वा न भवितुम् अर्हति अतः संस्कृतस्य अतितराम् आवश्यकता विद्यते इति अस्माभिः सम्यक् रीत्या अवगन्तव्यम् संस्कृतं संस्कृतस्य उपेक्षां कृत्वा यदि वयं चिन्तयामः यत् संप्रदायस्य संरक्षणं भविष्यति तत्तु कदापि भवितुं नार्हति न कदापि भवितुम् अर्हति संस्कृतस्य लोपः एतदर्थे सिद्धान्तस्य लोपः भविष्यति ये ख्रिस्तधर्मीयाः क्रिश्चियन्स् ते यत्र कुत्रापि भवतु तमिळदेशीयः भवतु कन्नडदेशीयः भवतु ते बालानाम् आङ्ग्लम् अवश्यमेव पाठयन्ति किमर्थं यतो हि तद्विहाय ते बैबल् इति पठितुं न शक्नोति ये मोहम्मदीयाः ते यत्र कुत्रापि आस्ट्रेलिया मध्ये भवतु मार्किन् युक्तराष्ट्रे भवतु यत्र कुत्रापि भवतु मया दृष्टं ते अवश्यमेव स्वबालानां उर्दू अथवा फार्सी इति पाठयन्ति यतो हि ते तु केमिकल् इञ्जिनियर् इति भवतु चिन्ता मास्तु परन्तु कदाचित् सः कुरान् इति पठेयुः तथैव हिब्रुदेशीयः इति हिब्रुदेशीयाः स्वबालान् यत्र कुत्रापि ते भवन्ति ते स्वबालान् अवश्यमेव हिब्रुभाषा इति पाठयन्ति वयं सनातनधर्मानुयायिनः हिन्दवः केवलम् एकमेव ये स्वबालान् संस्कृतं न पाठयन् ते स्वयमेव वदति ओ अयं तु अतीव क्लिष्टकरं भाषा अस्ति तर्हि सार्धद्विशतवर्षपर्यन्तं यद् आङ्ग्लैः अस्माभिः मस्तके प्रपूरितं यद् एषा भाषा तु केवलं मुष्टिमेयजनानाम् एषा भाषा न तु सर्वेषाम् अयं तु मृतभाषा इति अस्माकं गतानुगतिकाः मन्दमतयः तदेव अङ्गीकृत्य तदै तथैव कुर्वन्ति तेऽपि ब्रवीति अयं तु केवलं ब्राह्मणानां कृते अस्ति खलु ये धौतवस्त्रादिकं सन्धारयन् तिलकपौण्ड्रादिकं सन्धारयन् मन्दिरेषु गत्वा पाठादिकं कुर्वन्ति एषा भाषा तु केवलं तेषां कृते एव इति यद् भ्रमः तैः वराकैः उत्पादितं तदेव अनुसृत्य वयमपि यदि अग्रे गच्छामश्चेत् अस्माकं विनाशस्तु निश्चितमस्ति वेदाः स्मृतयः पुराणानि सर्वमपि अस्माकं वाङ्मयं संस्कृतेनैव लिखितमस्ति किमपि कारणमस्ति तत्र किमर्थं लिखितमस्ति अतः संस्कृतं विहाय यदि संस्कृतस्य विनाशः स्यात् तर्हि सनातनधर्मरूपी महिरूहस्य अपि विनाशः भविष्यति वृक्षस्य विनाशः भविष्यति श्रीमद्भागवतमे उक्तं यथा तरोर्मूलनिषेचनेन तृप्यन्ति तस्कन्धभुजोपशाखा तथैव तरोर्मूलनिषेचनेन तृप्यन्ति
अतः संस्कृतस्य यदि वयं सेवां संरक्षणं च कुर्मः तर्हि संस्कृतम् अस्मानपि उद्धरिष्यति, संस्कृतम् अस्मानपि पोषयिष्यति, यतोहि सर्वं शास्त्रेषु निहितं यत्किमपि विषयाः वर्तन्ते तत्सर्वमपि संस्कृतेनैव लिखितमस्ति, संस्कृतेनैव उपनिबद्धं वर्तते। अतः संस्कृतस्तु आधारः अस्ति, अतः संस्कृतस्य सम्प्रसारणं भवेत्। अयं प्रभुपादस्यापि ऐकान्तिकी इच्छा आसीत् खलु, तैः उक्तम् ऐ वाण्ट् आल् मै चिल्ड्रन् टु स्टडी संस्कृत एण्ड् इङ्ग्लिश्। इङ्ग्लिश् किमर्थं? यतो हि प्रचाराय, सर्वत्रेषु विदेशेषु प्रचारार्थम् आङ्ग्लभाषा अत्यावश्यकम्। परन्तु संस्कृतस्तु अतितरम् आवश्यकम् इति। यदि बाल्यकालात् एव कोऽपि बालः लघुलघुवाक्यानि निर्मीय वदति, भो अत्र आगच्छ, तिष्ठ, पिब, द्वारम् उद्घाटयतु इत्यादि इत्यादि, तर्हि अनन्तरं कदाचित् सः काठिन्यं तत्र न अनुभविष्यति खलु। मातृभाषावत् संस्कृतस्य प्रयोगं भवेत् बाल्यकालात् आरभ्य, एतदेव अस्माकं ध्येयं भवेत्। एवं च अनेनैव वर्त्मना भवद्भिः गच्छन्तु, संस्कृतकार्यम् अविरतं विदधतु। सर्वेषां भिन्नभिन्न कार्यादिकं भवन्ति एव, परन्तु एकं कार्यं सर्वेषां कृते भवेत्, तत्तु संस्कृतस्य सम्प्रसारणं। विरलाः एव जनाः भवन्ति खलु, संस्कृतस्य विषये रुचिस्तु अधुना सञ्जातम्। अहं तु वत्सरपञ्चकं पाठयन् अस्मि, जनानां रुचिरेव न भवति, भक्तानामपि तथा न भवति। इति तु अत्यन्त दुर्भाग्यस्य कारणम्। अतः यदि बालानां बाल्यकालात् एव पाठयन्ति चेत् ते अग्रे गत्वा संस्कृतस्य संरक्षणम् अवश्यमेव करिष्यन्ति इति विदित्वा बालानां तु अवश्यमेव पाठनीयं। तथापि भवन्ति, अहमपि अत्र पाठयन् अस्मि, अत्र बहवो जनाः इदानीं तेषामपि रुचिः प्राप्तं, यतोहि यद् वैदेशिकैः, न तु वैदेशिकैः, आङ्ग्लैः अस्माभिः मस्तके प्रपूरितं, यद् अयं तु अतीव क्लिष्टा भाषा, मृता भाषा इति यद् प्रपूरितं, तद् भीतिस्तु अधुनापि जनानां मनसि विद्यते। तत्तु अस्माभिरेव उत्पाटनीय, दूरीकार्य तथा यद् भ्रमः। एवं च संस्कृतस्य संरक्षणं सम्भाषणमाध्यमेनैव भविष्यति, यतोहि सम्भाषणं तु जनानां नितराम् अनुप्रेरयति। यदा ते लघुलघुवाक्यानि ब्रवीति तदा तेषामपि मनसि यद् भीतिर् बाल्यकालात् आरभ्य आसीत् तत् दूरे गच्छति। ओ खलु, वयमपि वक्तुं पारयामः, अमृतवाणी संस्कृतभाषा, नैव क्लिष्टा न च कठिना इति महर्षयः कवयः ब्रुवन्ति। सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया, सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया, अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना। अतः एतत् मनसि निधाय अग्रे सरन्तु, संस्कृतकार्यम् अविरतं विदधतु, एवं च जनानां जागरणमपि कुर्वन्तु। केसी शिक्षा संस्थानस्य प्रति मम यद् शुभेच्छा अस्ति तद् समभिवर्ध्य अहम् अत्रैव विरमामि, यतोहि अग्रे अष्टसु वादितेषु मम कक्षा प्रारभ्यते। अतः भरतचन्द्रमहोदयैः पुनः पुनः मम शुभेच्छा इति वितीर्य अहम् अत्रैव विरमामि। नमो नमः। हरे कृष्ण। धन्यवादः महोदय। रोहित जी, धन्यवादः आचार्य। भवताम् अवश्यं सान्निध्यं यदा यदा अस्माकं कृते प्राप्यते तदा तदा अस्माकं लाभः एव भवति, श्रवणसंस्कारः वा भवतु, बुद्धि विमर्शः वा भवतु,
ज्ञानवर्धनं वा भवतु एतादृशः बहवो हि विषयाः अस्माभिः तत्र तत्र भवतां विषयेषु भवतां भाषणेषु ज्ञायत एव अद्यापि भवतां कारणेन अस्माकं सर्वेषामपि अत्यन्तं मार्गदर्शनम् अभवत् अत्यन्तम् अस्माकं सर्वेषामपि भवन्तः उत्साहवर्धनम् अत्र आगत्य कृतवन्तः इति कारणेन पुनः पुनः भवतां कृते अहं कृतज्ञतां विनिवेदयामि एवञ्च भवतां धन्यवादमपि अत्र भवन्तः अस्माकं निवेदनम् अङ्गीकृत्य आगतवन्तः इति कारणेन भवतां हार्दं धन्यवादम् अहम् अत्र केसि शिक्षापक्षतः वितरोमि धन्यवादः अधुना कार्यक्रमम् अग्रे वयं सारयामः सर्वेषामपि अत्यन्तम् उत्साहः अद्य ये शिक्षार्थिनः सन्ति तेषां वर्तते तेषां कृते अधुना एषः अवसरः अस्ति अधुना तावत् कतिचन कार्यक्रमाः सन्ति तत्र प्रथमम् इदानीं ज्योतिमाताजी एकं संस्कृतगीतम् अत्र गायति सर्वेपि वयं स्वागतं कुर्मः ज्योतिमाताजी अत्र गीतं गायति हरे कृष्ण हस्तकुटुम्बम् ईशः स्नेहालूताता अङ्गुष्ठः अङ्गुष्ठः ईशः स्नेहालूताता अङ्गुष्ठः अङ्गुष्ठः निकटे निवसति ननु माता तर्जनी तर्जनी निकटे निवसति ननु माता तर्जनी तर्जनी ज्येष्ठा पुत्री दीर्घतमा मध्यमा मध्यमा ज्येष्ठा पुत्री दीर्घतमा मध्यमा मध्यमा तस्या भगिनी मनोरमा अनामिका अनामिका तस्या भगिनी मनोरमा अनामिका अनामिका कनिष्ठ बाला अन्ते च कनिष्ठ बाला अन्ते च कनिष्ठिका कनिष्ठिका हस्तकुटुम्बं मम पश्य हस्तकुटुम्बं मम पश्य हस्तद्वयेन प्रणमामि आशीर्वादं विन्दामि हस्तद्वयेन प्रणमामि आशीर्वादं विन्दामि हरे कृष्णा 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 हरे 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 रामा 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 हरे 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 कृष्णा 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 हरे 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 रामा राम रामा हरे हरे धन्यवाद अच्छा अद्भुतम अद्भुतम आसीत् हस्तकुटुम्ब बहु अद्भुतम अत्यन्तं रमणीयम् एतत् गीतं नाम ज्योतिजी गीतवती नाम एतादृशं सर्वम् अस्माकं पुरतः एतद् यद् जायमानम् अस्ति तत् दृष्ट्वा एव अत्यन्तम् आनन्दः जायमानः अस्ति अस्माकं तु सर्वेषामपि बहु सन्तोषः अस्ति अद्य सत्यं वदामि एवमेव एतं कार्यक्रमम् अग्रे सारयितुम् इदानीं ऋतुमाताजी आगच्छति एकां संस्कृतकथां स्वयं एषा एतां कथां लिखितवती चतुर्दश दिनेषु नाम संस्कृतं पठित्वा स्वयं कथां च लिखित्वा अत्र माताजी तां कथां वदति ऋतु माताजी हरे कृष्ण आचार्य मम शीर्षक मम कथा शीर्षक
चतुर श्रृगालः एकः श्रृगालः बहु चतुरम् अस्ति सः वनं गच्छति वनमध्ये सः द्राक्षा पश्यति श्रृगालः मुखे जलम् आगच्छति स द्राक्षा खादनार्थनम् उन्नत उन्नत कुर्दनम् करोति बहु संख्यायाम् उन्नत कुर्दनम् करित्वा सः श्रान्तः भवति तदनन्तरम् सः कोपभावेन वदति द्राक्षाः आम्लम् सन्ति हरे कृष्ण सुन्दरम् द्राक्षाः आम्लम् आम्लम् अस्ति यदि अहम् द्राक्षाफलम् खादामि तर्हि रोगी भवामि अतः एतद् द्राक्षाफलम् न खादामि इति सः श्रृगालः वदति उत्तमम् धन्यवादः ऋतुमाताजि अधुना तावत् अहम् अत्र अधिकं समयं न स्वीकरोमि कल्याणी माताजी अधुना आगच्छति कवितां वक्तुम् एतत् अनन्तरम् अस्ति अस्माकम् एकः विशिष्टं नाटकं कक्षा नाम कथा कविता अनन्तरमेव विशिष्टं नाटकं भविष्यति तस्मात् पूर्वं वयं कवितां शृणुमः माताजी कल्याणी माताजी हरे कृष्णाचार्य दण्डप्रणाम कविता एही एही वीर रे एही एही वीर रे वीरता विदेहि रे भारतस्य रक्षणाय जीवनं विदेहि रे एही एही वीर रे वीरता विदेहि रे भारतस्य रक्षणाय जीवनं विदेहि रे त्वं हि मार्गदर्शका त्वं हि देशरक्षका त्वं हि शत्रुनाशका कालनागतक्षका एही एही वीर रे वीरता विदेहि रे भारतस्य रक्षणाय जीवनं विदेहि रे साहसी सदा भवे वीरतम सदा भजे भारतीय संस्कृतिं मनसे सदा धरे एही एही वीर रे वीरता विदेहि रे भारतस्य रक्षणाय जीवनं विदेहि रे पदं पदं मिले चलेत् सतो सह मनो भवेत् भारतस्य गौरव सदा जये भवेत् एही एही वीर रे वीरता विदेहि रे भारतस्य रक्षणाय जीवनं प्रदेहि रे हरे कृष्णाचार्य उत्तमम् अद्भुतम् उत्तमम् इदानीम् अस्ति एकं विशिष्टं गीतं कल्याणी माताजी भवत्याः कृते धन्यवादाः सुन्दरम् एकां कथां भवती अपि कविताम् अत्र उक्तवती देशस्य ये सैनिकाः सन्ति तेषाम् उत्साहवर्धनम् अत्र भवती कवितामाध्यमेन कृतवती इति अस्माकं सर्वेषामपि सन्तोषः इदानीं तावत् ज्योतिमाताजी ऋतुमाताजी नीलं माताजी च एकं विशिष्टं नाटकम् अत्र प्रस्तुतं कुर्वन्ति अत्र नाटकस्य विशेषता का इत्युक्ते नाटकं सर्वम् अपि एताः स्वयम् एव लिखितवत्यः अस्माकं सहायता नासीत् किञ्चित् क्वचित् परिष्कारं किञ्चित् यदि अहं त्यजामि तर्हि सर्वम् एतेषां स्क्रिप्ट् नाटकलेखनं सर्वम् एते स्वयम् एताः स्वयं कृतवत्यः इति अत्यन्तं सन्तोषस्य विषयः इतोपि अधिकम् अहं न वदामि अहमपि तत्र द्रष्टुम् एक्सैटेड् अस्मि इति कारणेन उत्साहः अस्ति भरतमहोदय ऋतुजी नीलंजी अनन्तरम् एतेषां यदा यदा सम्भाषणं भवति भवान् पिन् कृत्वा गच्छतु एतेषां कृते आदौ नीलं माताजी आगच्छति अतः तस्याः कृते भवान् पिन् करोतु अनन्तरं ततः परं आगच्छति अस्माकं ऋतुमाताजी तेषां मध्ये सम्भाषणं भवति तदपि भवान् पिन् कृत्वा गच्छतु अस्तु आदौ तर्हि नाम एतेषां कृते अहम् आह्वयामि अत्र सर्वेपि आगत्य भवतां कौशलं प्रदर्शयन्तु नाटकं च सर्वेपि वयं पश्यामः
आचार्य स्टार्ट करें अब। हरिभक्ति कुत्र गतिवती हरिभक्ति कदापि पाठ्यम न करोति किम कुत्रवती आसीत हरिभक्ति ओ हरिभक्ति आगच्छतु माता आगच्छतु किम अभवत् सर्वे बालः पठनार्थं विद्यालयं गच्छन्ति भवती कदा गच्छति न माता अहं पाठशाला न गमिष्यामि मम ज्वरः अस्ति अरे आ सत्यं वदति ज्वरम् अस्ति चलं शीघ्रं चिकित्सालयं गच्छामः अहं चिकित्सालयं न गमिष्यामि वादनम् अस्ति नीलम जी I'm audible, आचार्य आमाम भो दशावादनम् अस्ति इदानीं पर्यन्तम् अपि रोगी नागच्छति किं कारणम् अस्ति तावत् पर्यन्तम् अहम् अर्चनं करोमि सर्वे भवन्तु रोगिणः सर्वे सन्तु दुःखामयः सर्वे अभद्राणि पश्यन्तु न कश्यति सुखभावहेत् ॐ अशान्ति अशान्ति अशान्तिः हे प्रभु रोग देहि विपदा देहि करुणा ना देहि करुणा ना देहि ये ना भवः जना गच्छतु हे प्रभु वैद्यः वैद्यः मम उदरे बहु पीडा अस्ति हे वैद्यः मम उदरे बहु पीडा अस्ति बहु वेदना अस्ति आगच्छतु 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 उपविशतु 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 वदामि वदतु वदतु मम उदरे बहु वेदना अस्ति किमपि करोतु निवारणं करोतु पीडा अस्ति मुखम् उद्घाटतु जिह्वा उद्घाटतु ज्वरः नास्ति खलु भोहो वैद्या मम उदरे पीडा अस्ति उदरे पीडा अस्ति नेत्रम् उद्घाटतु नेत्रम् उद्घाटतु उच्चैनी श्वासं स्वीकरोतु ज्वरः नास्ति खलु हे गोविन्द एतं कोऽपि वदतु मम उदरे पीडा अस्ति बहु वेदना अस्ति अस्तु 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 ओ उदरे वेदना अस्ति ओ वदतु वदतु किं किं खादितवती वस्तूनि न खादितवती केवलं त्रयं वस्तूनि खादितवती पञ्चविंशत पूरिका किलाटः शाकं च खादनार्थं जीवति वा न न इडली न खादितवती दोसा अपि न खादितवती पकोड़ा दही वड़ा पानीपुरी लड्डुकं कुंडलिनीं अपि न खादितवती मम प्रिय अत्यंत प्रियं आइसक्रीम त्यक्तवती एतत् किमर्थं त्यक्तवती केवलं शतं रसगोलकं अपि खादितवती
ओ भवती मानवा उत दानवा भवान न खादति वा हाँ न खादति वा ओहो वैद्या मम उदरे बहु पीड़ा अस्ति अस्तु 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 अहो अहम् एकं गोलिकां ददामि हो एकं प्रातः एकं मध्याह्ने एकं रात्रिकाले सम्यक् एतान् गोलिकाम् एतावत् सर्वं खादित्वा स्वीकरोमि खलु भवत्याः उदरे पीड़ा नास्ति मस्तिष्क कार्यं न करोति भवती मनोरोगी चिकित्सालय गच्छतु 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 अहम् भवत्याः उपचारं कर्तुं न शक्नोमि न शक्नोमि न शक्नोमि गच्छतु वैद्य किमपि करोतु गच्छतु गच्छतु गमनात् पूर्वकं मम शुल्कं तत्वा गच्छतु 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 हे गोविंद भवान वैद्यः के दानवः दानवः हो कथं कथं रोगी सन्ति हा कथं कथं रोगी अस्ति किमपि न जायते हरि भक्ति आगच्छतु वयं वैद्यं समीपं गच्छामः नास्ति मदजी माता मम ज्वर नास्ति एष वैद्य सम्यक् न अस्ति आगच्छतु आगच्छतु अहं भवत्याः सम्यक् उपचारं करोमि आगच्छतु आगच्छतु हरि भक्ति अहं न उपविष्यामि माता वैद्यराजः नमस्तुभ्यं यमराज सहोदरः यम हरति प्राणानां प्राणानि वैद्यः प्राण धनानि च अस्मिन् समाजे बहवः तादृशः जनाः सन्ति ये उत्कोच भ्रष्टाचारः छल द्वारा उन्नतं स्थानं तु प्राप्नुवन्ति परन्तु ते तस्य स्थानस्य कृते योज्ञाः न भवन्ति तथा सर्वदा समाजस्य हानिम् एव कुर्वन्ति आगच्छन्तु वयं सर्वे अत्र अद्य संकल्पं कुरुमः यत् भारतीय शिक्षण पद्धति द्वारा धर्मार्थ काम मोक्षादीनाम अनुसरणं कृत्वा समाजस्य विकासे स्वयोगदानं दद्मः भारतं पुनः विश्वगुरु स्थाने प्राप्यामः धन्यवादः जयतु संस्कृतं जयतु भारतं वंदे गुरु परंपरा हरे कृष्ण ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःख भाग् भवेत् ॐ शान्ति शान्ति शान्तिः समाप्ति धन्यवाद अत्यद्भुतम् अत्यद्भुतम् हरि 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 अति अद्भुतम् आसीत् एतत्तु ऋतुमाताजी नीलमाताजी पुनः हरिभक्ति माता विस्मृतवान् नाम ज्योतिमाताजी अत्यधिकम् अति अति सुन्दरम् आसीत् अति अद्भुतम् आसीत् हरे कृष्ण धन्यवाद आचार्य हरे सर्वे भवन्तु सुखिनः एव अस्ति सर्वे भवन्तु दुःखिनः मास्तु
सर्वे सुखिनः एव भवन्तु। एतत् दृष्ट्वा अहं तु बहु विस्मय जातः। माताजी नीलम माताजी ऋतुमा सर्वे बहु अत्यधिक बहु उत्तमं बहु उत्तमरीत्या सिद्धा भवति इदानीं संस्कृत संस्कृतकक्षायां बहु उत्तमम् अद्भुतम्। हरे कृष्ण हास्यमपि अस्ति अद्भुतम्। चतुर्दश दिनेषु एतावत् कर्तुं शक्यते इति आश्चर्यं केवलम् आश्चर्यमेव। चतुर्दश दिनेषु एतावत् नाटकं स्वयं लिखित्वा तत्र एक्टिङ्ग् कृत्वा सर्वं कर्तव्यम् इत्युक्ते महान् सन्तोषः। आमां सत्यं सत्यम्, एतत्तु अद्भुतम् अभवत् इदानीं। सर्वे छात्रा एव सर्वम् उपविश्य गीतं गानं करणीयं, पुनः नाटकमपि, बहु अद्भुतं। हसित्वा हसित्वा मम तु बहु वेदना अभवत् तत्र सर्वत्र। बहु उत्तमम् आसीत्, अद्भुतम् आसीत्। आमामामां बहु उत्तमं। हरे कृष्ण। इतोपि अग्रे इतोपि कार्यक्रमाः वर्तन्ते, तत्र तावत् इदानीं गीतं गातुं पुनः आगच्छति मीना माताजी। माताजी भवत्याः स्वागतम् अत्र, गीतगानेन सर्वेषामपि मनः रञ्जयतु। हरे कृष्ण। एक बाल्यगीतम् अस्ति, पश्य पश्य रे आकाशे, पश्य पश्य रे आकाशे, दहिते दहिते महद्विमानं, दयते दयते महद्विमानं, जुई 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 जुई, नादं करोति विपुलम्, नादं करोति विपुलं, नीलं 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 गगनं, नीलं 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 गगनं, हरितं हरितं गृणं, हरितं हरितं गृणं, तुङ्गं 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 शिखरं, तुङ्गं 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 शिखरं, करोति रे पारं, करोति रे पारं, पश्य पश्य रे आकाशे, पश्य पश्य रे आकाशे, दयते दयते महद्विमानं, दयते दयते महद्विमानं, जुई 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 जुई, धवलम् अङ्गं गरुडाकारं, धवलम् अङ्गं गरुडाकारं, लुक् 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 दीपसमेतं, लुक् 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 दीपसमेतं, यातायातं वायुसमेतं, यातायातं वायुसमेतं, करोति रे प्रतिदिनं, करोति रे प्रतिदिनं, पश्य पश्य रे आकाशे, पश्य पश्य रे आकाशे, दयते दयते महद्विमानं, दयते दयते महद्विमान। हरे कृष्ण। धन्यवाद। हरि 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 हरि। बहु उत्साह सन्ति सर्वेषां, बहु अद्भुतम् अद्भुतम् अद्भुतम्। हरे कृष्ण। अत्यन्तं रमणीयं गीतं गीतवती मीना माताजी, तस्याः कृते अपि हार्दं धन्यवादम् अहं करोमि। अत्यन्तं नाम अस्माकं बाल्यकालं, अहं मम अस्माकं यत् बच्पन् अस्ति खलु,
वयं तत्र स्मः इदानीं वयं बाल्यकाले एतादृशं कुर्मः स्मः इदानीं वयं बाल्यावस्थाम् अस्माकं वयं जीवनं कुर्मः इति अस्माकं मम तु बहु आनन्दः भवति एतत् सर्वं दृष्ट्वा एतत् श्रुत्वा नाम कक्षायामपि बहुवारम् उक्तवान् अस्मि एषः गणः मम कदापि न विस्मर्यते मम जीवने इदानीम् एकं स्टेम्प् अभवत् एतत् अत्र सर्वेषामपि नाम एतादृशम् अद्भुतं प्रस्तुतयः सन्ति अद्भुतमस्ति एतावन् उत्साहः नाम नाम परिचय एतेषाम् एव पितृभ्याम् एतावन् उत्साहः अस्ति बालानाम् इतोप्यधिकम् अस्ति इति वयं प्रतिदिनं पाठयामः परन्तु नाम अद्भुतं शब्दाः न सन्ति मम पार्श्वे अस्तु भवतु एतावदेव अत्र उक्त्वा अग्रे तावत् पुनः इदानीं चरितामाताजी अस्ति चरितामाताजी कथां वदिष्यति माताजी भवत्याः हार्दं स्वागतम् अत्र कथां भवती वदतु The fox and the crow. एकस्मिन् वनम् अस्ति तत् वने एकः शृगालः वसति स्म सः शृगालस्य बुभुक्षमस्ति सर्वत्र अन्वेषणं कुर्वन्ति परन्तु सः शृगालः कुत्रापि आहारं न प्राप्तवान् अतः सः दुःखितः अभवत् एकः काकः आकाशमार्गेण आगच्छति तस्य मुखे आपूपखण्डः अस्ति तदा शृगालः तं काकं पश्यति काकस्य मुखे अपूपखण्डः पश्यति अपि चिन्तयति अपूपखण्डः कथम् अपहरणीयः सः काकः बहु दूरं गच्छति सः काकः एकस्य वृक्षस्य उपविशत् शृगालः अपि तत्र आगच्छति सः काकम् अवदत् काकः काकः भवतः बहु सुन्दरः अस्ति स्वरः अतिमधुरम् अस्ति शृगालस्य प्रशंसा श्रुत्वा काकः सन्तोषः अस्ति शृगालः अवदत् काकः काकः एकं मधुरं गीतं गायतु अहं मधुरस्वरं शृणोतु इच्छामि शृगालस्य वचनं श्रुत्वा काकः प्रसन्नः अस्ति काकः गानाय मुखस्य उद्घाटनम् अकरोत् काकः मुखे अपूपखण्डः अपतत् शृगालः तत् अपूपखण्डः गृहीतवान् तत् पश्यति काकः मूर्खतां ज्ञात्वा लज्जितः अभवत् अतः उद्यते चाटुवचनेषु कहापि विश्वासेन करणीयः धन्यवादः प्रभु उत्तमम् अद्भुतं हरिहरि शृगालस्य चातुर्यम् अद्भुतम् एतां कथामपि सरितामाताजी स्वयमेव लिखितवती इत्यपि अत्यन्तं मम सन्तोषः भवति सर्वेपि बहु परिश्रमं कृत्वा अत्र आगतवन्तः माताजी भवत्याः कथापि अद्भुता आसीत् नाम चतुर्दशदिनेषु कोऽपि एवं लेखितुं न शक्नोति बहुत्र अहं प्रायः 1,000+ पाठितवान् अस्मि परन्तु विदिन् 14 डेज एतावत् सम्यक् रूपेण कथालेखनं नास्ति अद्भुतम् अस्ति बहु सम्यक् अस्ति धन्यवादः न सन्ति मम पार्श्वे
चतुर्दश दिनेषु कोऽपि न लेखितुं शक्नोति एतावत् बहुत ज्यादा ब्रिलियंट छात्र अभी न शक्य थे भवता तो उत्साह अस्ति इति कारणे भवन्तः लिखितवन्तः इति अत्यन्तं सन्तोषः अस्ति धन्यवादः प्रभु अधुना तावत् कार्यक्रमस्य यद्यपि समाप्तिः कर्तुं वयं न इच्छामः तथापि इदानीं सः कालः अपि आगतः यस्मिन् समये वयम् इदानीं किञ्चित् किञ्चित् समाप्तिं प्रति गच्छन्तः स्मः अधुना तावत् स्वानुभवं वक्तुं चतुर्दशदिनानां कथं तेषाम् अनुभवः आसीत् वर्गस्य कथम् अनुभवः आसीत् इति वक्तुं तीर्थपाद महोदयः अत्र आगच्छति महोदयस्य अहं स्वागतं करोमि महोदय तत्र भवान् आगत्य भवतः चतुर्दशदिनानां वर्गस्य कथम् अनुभवः आसीत् इति आगत्य भवान् वदतु इति हरिकृष्णभरचन्द्रमहोदय रोहिताचार्य उपस्थित केसी शिक्षायाः परिवार एवं संस्कृत शिविरस्य छात्रः अहं केसी शिक्षायाः संस्थाकं भरचन्द्रमहोदय धन्यवाद करोमि यतो हि भवतः कारणेन एव एतत् सुअवसर वयं प्राप्तवन्तः अहं मम चतुर्दश दिनानां शिविरस्य अनुभवं संस्कृत भाषया अनुभव वदामि अहं बाल्यकाले नवमतः दशम कक्षाया पर्यन्त संस्कृत पठितवान् किञ्चित् किञ्चित् संस्कृत व्याकरणं अपि पठितवान् तत्र अनन्तरम् अहं संस्कृत न पठितवान् तत्र पश्चात् अधुना एव संस्कृतशिबिरे प्रवेश कृतवान् मम संस्कृतविषये पुनः सम्पर्क भक्तिपथे आगमन अनन्तरम् अभवत् भगवद्गीतायाः श्लोकं श्रीमद्भागवतस्य मधुर श्लोक उपदेशामृता एवं ब्रह्मसंहितायाः श्लोक पठनान्तरं मम हृदये संस्कृतभाषा पठने इच्छा अभवत् कालान्तरे बहु अवसर अपि प्राप्तवान् परन्तु अहं न पठितवान् ईश्वरस्य स्वीकृतिं विना एक तृणम् अपि कम्पनं न भवति भरतमहोदयस्य अनुग्रहेण इदं संस्कृत सम्भाषण शिबिरम् अभवत् इदं चतुर्दश दिनात्मक संस्कृत शिबिरं बहु लाभदायक आसीत् एतानि चतुर्दश दिवसानि गतानि इति अहं न ज्ञातवान् रोहित आचार्य अपि अस्माकं कृते अति सरलभावेन पठितवान् आचार्य हसयित्वा अस्माकं कृते पाठितवान् अहं रोहित आचार्यस्य अपि धन्यवाद करोमि यतो हि तस्य कारणेन अहं किञ्चित् संस्कृत सम्भाषण कृतवान् अहम् एक दृढनिश्चयं करोमि यत् 2020 तः परिवारेण सह केवल संस्कृत भाषणम् एवं करोमि हरि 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 रोहित आचार्य नास्ति रेकॉर्डिंग शृणोति प्रायः पुनः आगच्छति बहु अद्भुतं बहु उत्तमरीतेन भवान् उक्तवान् तीर्थपाद प्रभु बहु उत्तमम् अद्भुतम् अभवत् अहमपि बहु विस्मयः जातः कथम् इति चतुर्दशदिनाङ्के एव भवन्तः सर्वे श्रद्धा एव तत्र ज्ञातुं शक्यते भवतः श्रद्धा लघु छात्र एव भवन्तः सर्वे बहु सुन्दररीत्या भवन्तः सर्वं प्रयत्नं कृतवन्तः सर्वम् उक्तवन्तः बहु विस्मयः जातः अहं भवन्तः नाटककौशलं नीलं मातुः वा ऋतुमातुः वा ज्योतिमातुः वा नाटककौशलं तु अद्भुतम् अस्ति मीनामातुः पुनः चरित्रामातुः
गानं वा कथावाचनं वा अद्भुतं कल्याणी मातु अपि अद्भुतं अद्भुतं आसीत् भवतः कारण यतो हि इदानी कार्यक्रमं संभव आचार्य न न न मम तु केवल निमित्त मात्रमेव भवन्तः एव सर्वं श्रद्धा भगवत कृपया एव सर्वं सिद्ध्यते पुनः मम चिंता यथा अस्ति चिंतना भव चतुर्दश दिन चतुर्दश दिनात्मक यत् कार्यक्रम इदानीम् अभवत् पुनः अग्रिम चतुर्दश कक्षायां कुर्मः तथैव किमर्थम् इत्युक्ते इतोपि वर्धनार्थम् इतोपि अभ्यासार्थं पुनः कुर्मः यथा तावदेव चतुर्दश द्वितीय मध्यम वर्ग इति कुर्मः लघु वर्गः पुनः कदाचित् कुर्मः अन्येषां कृते ये न आगन्तुं शक्नोति तेषां कृते पुनः कुर्मः परन्तु यत् इदानीं यद् अस्ति वर्गः मध्यमवर्गरूपेण पुनः चतुर्दशदिनात्मककार्यक्रमं कुर्मः किञ्चित् कालानन्तरं किञ्चित् दशदिना वा अत्यधिककालानन्तरम् इत्युक्ते पुनः विस्मृतवन्तः वयं विस्मरामि अवश्यं दशदिनात्मक अभ्यासं तदनन्तरं पुनः तथा मध्यमवर्ग कुर्मः रोहिताचार्येण अहं पुनः निवेदयामि तद्विषयं सः अपि अवश्यं करिष्यति इति मन्ये भवन्तः अपि श्रद्धा दृष्ट्वा अहं तु भवन्तं श्रद्धा दृष्ट्वा भवन्तम् उत्साहं दृष्ट्वा मम तु बहु अतीव आमोदिष्ये मम तु मम हृदये तु अद्भुतम् अभवत् एतत्तु सर्वं भवति कृपया एव सर्वं प्रचलति एतत्तु कार्यं बहु अद्भुतम् अभवत् पुनः तथैव कुर्मः उत्तमम् आचार्य धन्यवादः आचार्य बहु धन्यवादः नीलं मातुः तु मम बहु अद्भुतं नीलं माताजी तु स्मृत्वा स्मृत्वा एव बहु हास्यम् अभवत् मम तु अद्भुतम् ऑल ग्लोरीज टू केसी शिक्षा आचार्य रोहित आचार्य ऑल ऑल वंडरफुल सर्वे रोहित रोहित जी आगत आगत महोदय ओ हरे कृष्ण क्षम्यतां किञ्चित् तीर्थपाद महोदय तु बहु अद्भुतरीत्या उक्तवान् बहु विस्मयः जातः मया तु एतावत् अहं न चिन्तितवान् यथा भविष्यति इति अद्भुतम् अभवत् चतुर्दशदिनात्मककार्यक्रमं तु बहु अद्भुतम् अभवत् इदानीम् अग्रेपि मध्यमवर्गः कुर्मः इति अहं एतेषां कृते एव मध्यमवर्गः कुर्मः लघुवर्गः अपि कुर्मः अग्रिम परन्तु मध्यमवर्ग एतेषां कृते पुनः कुर्मः प्रायः अवश्यं मीना माताजी अपि मीना माताजी अस्ति तस्याः अपि अनुभवः अस्ति मीना माताजी उक्तवती एवम् इदानीं मीना माताजी भवत्याः अपि हार्दं स्वागतम् अत्र भवत्याः अनुभवः अस्ति न श्रूयते माताजि हरे कृष्ण प्रथमं धन्यवादम् अहं केसी शिक्षायाः संस्थापक महोदयं भरतचन्द्र महोदय धन्यवादं करोमि यतो हि भवतः कारणेन एव एतं सुअवसरं वयं प्राप्तवती हरे कृष्ण बहु लघु श्रूयते किं कारणेन न जानामि परन्तु चिन्ता नास्ति हरे कृष्ण चिन्ता नास्ति माताजि किं जानाति श्रूयते चिन्ता नास्ति वदतु संस्कृतभाषा सर्वप्राचीन भाषा अस्ति तमिल मम मातृभाषा अस्ति
विद्यालये हिंदी मराठी आंग्ल भाषा च अहम पठवती परंतु संस्कृतम अहम श्लोक माध्यमेन एव श्रुतवती। मम पुत्री माधवी अस्ति, सा केसी शिक्षा ऑनलाइन विद्यालये पोगंडा बी कक्षायां पठति। तत्र रोहित आचार्य संस्कृत अध्यापक अस्ति। माधवी गृहे किंचित किंचित संस्कृत भाषायां वदति, परंतु अहम माधव्या सह संभाषण कर्तुं न शक्नोमि। अतएव अहम अत्र चतुर्दश दिनार्थमकं संस्कृत कक्षायां प्रवेशं कृतवती। अत्र कक्षायां अहम बहु आनंदं प्राप्तयामि। रोहित आचार्य केवलं चतुर्दश दिवसे संस्कृतस्य बहु मूल्य पाठं तः अकस्माकं कृत सरलतया पाठितवान्। अहम संस्कृत भाषायां लेखनं करोमि इति स्वप्ने अपि न चिन्तितवती। अहम रोहित आचार्यस्य कृते धन्यवाद करोमि। इदानीम् अहम एक श्लोकं वदामि। आचार्यात पादमादत्ते पादं शिष्ये स्वमेदया। मताजी म्यूट अभवत्। धन्यवाद रोहित जी, कक्षायां सर्व माताजी प्रभुजी च इति सर्वेभ्य अहम बहु पाठितवती। अहम सर्वस्य धन्यवादं करोमि। हरे कृष्ण। एतत् तु विस्मयः जातः, कथम् इति अभवत् इति अहं चिन्तयन् अस्मि। चतुर्दशदिनात्मके एव एतत् सम्भवति वा इति। अत्र किमर्थम् एवं सम्भवति इत्युक्ते, प्रतिदिनं यदि वयं पठामः तस्य सप्ताहे एकं दिनं पठामः, दिनद्वयं विरामः, तृतीयदिने इति यदि कुर्मः दिनपूर्तिः भवति, समयः बहु अधिकः, मासत्रयम् अभवत् वयं पठितवन्तः, किमपि न ज्ञातम् इति भवति। अत्र एकं दिनं क्रमेण यदि वयं कुत्रापि प्रहारं कुर्मः तत् शीघ्रं फलति। अद्भुतं जातः एतेन कारणेन सर्वेपि, नाम मीनाजी अद्भुतं भवति अपि उक्तवती, मम बहु सुन्दरम् आसीत्, बहु स्पष्टम् उच्चारणं, बहु समीचीनतया विषयस्य उपस्थापनं सर्वम् आसीत् इति अत्यन्तं सन्तोषस्य विषयः। इतः परं भवती अपि माधव्या सह संस्कृतेन सम्भाषणं कर्तुं शक्नोति इति सन्तोषः। धन्यवादाः जी, सुन्दरम्। अस्तु, अधुना तावत् प्रायः सर्वेपि कार्यक्रमाः अत्रैव समाप्ताः। ये केपि स्वेच्छया किमपि यदि वक्तुं शक्नुवन्ति, वक्तुम् इच्छन्ति अनुभवं, गीतं, कथाम् इति किमपि यदि अस्ति, तर्हि भवतां कृते अवश्यं स्वागतम् अस्ति। नो चेत् वयम् अत्रैव अत्र एतं कार्यक्रमं समापयामः। यदि भवताम् अत्र इच्छा अस्ति, स्वेच्छया किमपि वक्तुम् इच्छन्ति, येषां कृते अवसरः न प्राप्तः, तेषां स्वागतम् अस्ति। कोऽपि अस्ति वा वक्तुं शक्नोति, वक्तुम् इच्छति यः? किं नास्ति आचार्य? नास्ति प्रायः। अस्तु, तर्हि भरत् महोदय, भवान् यदि किमपि वक्तुम् इच्छति भवान् अपि वक्तुं शक्नोति। न, एतत् अद्भुतः जातः इति मम, अहं तु बहु किमपि वक्तुं न शक्नोमि। अद्भुतम्, एतत्तु अद्भुतम् एव, कथम् इति अहमपि चिन्तयन् अस्मि। बहु उत्साहं, बहु
अभ्यासमपि जातः बहु श्रद्धापि अस्ति वर्गः तु बहु अद्भुतः अभवत् तथैव पुनः कुर्मः पुनः चतुर्दश दिनात्मक कार्यक्रमं कुर्मः एतेषां कृते इति चिन्तयन् अस्मि किं वक्तव्यम् अद्भुतं हरे कृष्ण हरे हरि धन्यवादः महोदय अधुना लास्यायाः कृते अहम् अत्र आह्वयामि लास्याम् अत्र आह्वयामि लास्या सर्वेषामपि धन्यवादार्पणम् अत्र करिष्यति लास्या हरे कृष्ण आचार्य प्रणाम परमादरणीयः मुख्य अतिथि तुषारबन्धु उपाध्याय महोदयः केशिशिक्षायाः संस्थापकः भरतचन्द्रमहोदयः रोहितमहोदयः अन्ये च अत्र उपस्थिताः सर्वे अपि वैष्णवाः अद्य संस्कृतसम्भाषणवर्गस्य समारोपः अस्ति अस्माकम् अनुरोधम् अङ्गीकृत्य अत्र तुषारबन्धु उपाध्यायमहोदयः आगतवान् अस्माकं कृते च उद्बोधनं कृतवान् तस्मै महोदयाय हार्द्यं धन्यवादं वदामि भरतमहोदयम् अस्य वर्गस्य कारणीभूतः तेन कारणेन एव एषः वर्गः आरब्धः अतः तस्मै अपि धन्यवादः रोहितमहोदयः अस्य वर्गस्य शिक्षकः अतः तस्मै अपि धन्यवादः समर्पयामि बहु सुन्दरं नाटकं मधुराणि गीतानि रमणीयः कथा च सर्वे अपि बहु उत्साहेन उक्तवन्तः इति बहु सन्तोषः अतः तेषां सर्वेषां कृते अपि धन्यवाद करोमि परोक्षरूपेण प्रत्यक्षरूपेण च ये सहायतां कृतवन्तः तेषां सर्वेषां कृते अपि धन्यवादः कृत्वा विरामामि धन्यवादः अद्भुतं सुन्दरं धन्यवादं कृतवत्यै लास्यायै अपि धन्यवादाः अन्ये च सर्वे अत्र ये उपस्थिताः तेषां सर्वेषां कृते अपि पुनः पुनः धन्यवादान् अहम् अत्र समर्पयामि भवतां कारणेन एव एषः वर्गः इति अभवत् अत्र एषा रात्रि अविस्मरणीया रात्रि अभवत् इति एतां विस्मर्तुं न शक्नुमः कदापि अतः सर्वेषामपि भवतां कृते धन्यवादः भवतु महोदय किमपि वक्तव्यं वा अथवा समापयामः हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे हरे श्रील प्रभुपाद की जय आचार्य अधुना अन्ते जी ऋतु श्री हरेर्नाम अष्टकम् मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलं पावनं पावनेभ्योऽपि हरेर्नामेव केवलम् मधुरं मधुरेभ्यो
मंगलेभ्यो अपि मंगलम् पावनं पावनेभ्यो अपि हरेर्नामेव केवलम् आब्रह्मस्तंभ पर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरेर्नामेव केवलम् स गुरुः स पिता चापि सा बांध माता बांधवो अपि सः शिक्षये चेत् सदा स्मर्तुं हरेर्नामेव केवलम् निश्वासेन हि विश्वासः कदा रुद्धो भविष्यति कीर्तनीयामतो बाल्यात् हरेर्नामेव केवलम् हरिः सदा वसत तत्र यत्र भागवता जना गायन्ति भक्तिभावेन हरेर्नामेव केवलम् अहो दुःखं महादुःखं दुःखात् दुःखतरं यतः काचायं विस्मृतं रत्ना हरेर्नामेव केवलम् दीयतां दीयतां कर्णो नीयतां नीयतां वचः गीयतां गीयतां नित्यम् हरेर्नामेव केवलम् तृणाकृत्य जगत सर्वं राजते सकला परम् चिदानन्दमयं शूतम् हरेर्नामेव केवलम् मधुरं मधुरेभ्यो अपि मंगलेभ्यो अपि मंगलम् पावनं पावनेभ्यो अपि हरेर्नामेव केवलम् हरेर्नामेव केवलम् हरेर्नामेव केवलम् हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे धन्यवाद हरे कृष्णा अद्भुतम अद्भुतम
धन्यवाद शुभरात्रि धन्यवाद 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 आचार्य हरे कृष्ण हरि हरि धन्यवाद अद्भुत हरे कृष्ण पुनर्मिलामः दशदिनात्मक दशदिनानन्तरं पुनः चतुर्दश दिनात्मक कार्यक्रम कुर्मः अवश्यं पश्यामः कृष्ण कृपया किं जायते धन्यवाद आचार्य अद्भुतं जायते हरे कृष्ण हरे कृष्ण आचार्य हरे कृष्ण प्रणाम Thank you.